नमो नमः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं 17 अभ्यासस्य तृतीयं भागं पठामः। अस्मिन् अभ्यासे वयं ल्यप् प्रत्ययं पठामः। अस्माभिः पूर्वं क्त्वा प्रत्ययः पठितः। स्मरन्ति खलु? क्त्वा प्रत्ययः कदा भवति? आम्, यदा एकः एव कर्ता क्रियाद्वयं करोति तदा पूर्वक्रियापदस्य क्त्वा प्रत्ययः भवति। यथा बालकः ओदनं खादित्वा जलं पिबति। अत्र बालकः ओदनं खादति, बालकः जलं पिबति। अत्र एकः एव कर्ता क्रियाद्वयं च वर्तते, अतः पूर्वक्रियायाः क्त्वा प्रत्ययः भवति। अधुना अस्मिन्नेव अर्थे ल्यप् प्रत्ययं पठामः। एतानि वाक्यानि पश्यन्तु। माता लड्डुकं निर्माय पुत्राय ददाति। छात्रः पाठम् अधीत्य परीक्षां लिखति। छात्रा परीक्षासु समीचीन अंकानि प्राप्य उन्नतिं प्राप्नोति। गोविन्दः कार्यं शीघ्रं समाप्य गृहं गच्छति। शिष्याः उत्थाय गुरुं नमन्ति। बालकः उपविश्य गृहकार्यं लिखति। अत्र स्थूलाक्षरैः निर्दिष्टानि पदानि कानि वदन्तु? निर्माय, अधीत्य, प्राप्य, समाप्य, उत्थाय, उपविश्य। अत्र सर्वत्रापि अन्ते य इति ध्वनिः श्रूयते खलु? एषः एव ल्यप् प्रत्ययः। एतानि पदानि ल्यबन्तपदानि इति कथ्यन्ते। यद्यपि प्रत्ययः वर्तते ल्यप् इति, परन्तु पदानि पश्यन्तु। निर्माय, अवगम्य, प्राप्य, समाप्य, उत्थाय, उपविश्य इति। प्रयोगे य इति वर्णः एव अवशिष्टः भवति। ल्यप् इति न, ल प इति उभयोः वर्णयोः लोपः भवति। ल्यप् कदा भवति इति अधुना पठामः। यदि धातोः पूर्वम् उपसर्गः अनन्तरं क्त्वा प्रत्ययः भवति तर्हि तस्य क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। यथा अनुभूय इति। अत्र भू इति धातुः वर्तते। अनु इति धातोः पूर्वं वर्तते सः एव उपसर्गः। तस्मात् क्त्वा प्रत्ययं कुर्मः। अनु, भू, क्त्वा इति वर्तते। धातोः पूर्वम् उपसर्गः वर्तते, अतः अधुना क्त्वा स्थाने ल्यप् भवति, अर्थात् क्त्वा गच्छति। अत्र ल्यप् भवति। सम्प्रति उपसर्गः नाम कः इति शङ्का भवति। उपसर्गः धातोः पूर्वं भवति। उपसर्गयोजनेन धातुषु कदाचित् अर्थविपरिणामः, कदाचित् विशिष्टार्थः च भवति। यथा छात्रः विद्यालयं गच्छति, अर्थात् छात्र विद्यालय जाता है। छात्रः विद्यालयात् आगच्छति, अर्थात् छात्र विद्यालय से आता है। पूर्वस्मिन् वाक्ये गच्छति इति क्रियापदस्य अर्थः जाता है इति अस्ति। अपरस्मिन् वाक्ये गच्छति इति क्रियापदस्य पूर्वम् आङ् इति उपसर्गः वर्तते। तेन आता है इति अर्थः परिवर्तितः भवति। अधुना विशिष्टार्थस्य उदाहरणं पश्यामः। शिष्यः गुरुं नमति, अर्थात शिष्य गुरु को प्रणाम करता है। शिष्यः गुरुं प्रणमति, अर्थात शिष्य गुरु को प्रणाम करता है।
अत्र नमति इति क्रियापदस्य प्रणामकर्ता है इति अर्थः। प्रणमति इत्यस्यापि प्रणामकर्ता है इति अर्थः। उभयत्र अर्थः समानः वर्तते। प्रणमति इत्यत्र प्र इति उपसर्गयोजनेन अर्थे विपरिणामः नास्ति। उपसर्गाः धातोः पूर्वं भवन्ति। प्रथमम् उपसर्गः अनन्तरं धातुः, तस्मात् क्त्वा प्रत्यये कृते तस्य क्त्वा प्रत्ययस्य स्थाने ल्यप् प्रत्ययः भवति। अधुना धातोः क्त्वान्तरूपाणि ल्यबन्तरूपाणि च पश्यामः। दा धातोः क्त्वा प्रत्ययान्तरूपं भवति दत्त्वा इति। ल्यबन्तरूपं च भवति प्रदाय इति। एवमेव स्था धातोः स्थित्वा प्रस्थाय, ज्ञा धातोः ज्ञात्वा विज्ञाय, जी धातोः जित्वा विजित्य, नी धातोः नीत्वा आनीय, भू धातोः भूत्वा अनुभूय, सृ धातोः श्रुत्वा उपसृत्य, लिख् धातोः लिखित्वा विलिख्य, त्यज् धातोः त्यक्त्वा परित्यज्य, पीड् धातोः पीडित्वा सम्पीड्य, क्रम धातोः क्रमित्वा आक्रम्य, गम धातोः गत्वा आगत्य इत्यादि। अधुना क्त्वा प्रत्ययस्य स्थाने ल्यप् प्रत्ययः कथं भवति इति ज्ञात्वा प्रश्ननिर्माणं कुर्मः। प्रथमं माता पितरौ प्रणम्य पुत्रः विदेशं गच्छति। अस्य वाक्यस्य प्रश्ननिर्माणं कथं भवति इति पश्यन्तु। कौ प्रणम्य पुत्रः विदेशं गच्छति? द्वितीयम् अस्ति छात्राः पुस्तकानि अधीत्य पाठं स्मरन्ति। अस्य एवं भवति प्रश्नः, छात्राः कानि अधीत्य पाठं स्मरन्ति? तृतीयं वर्तते भक्तः शिवं सम्पूज्य सुखं लभते। भक्तः कं सम्पूज्य सुखं लभते? चतुर्थम् अस्ति सेवकः स्वामिनं प्रशंस्य सुखं लभते। अस्य वाक्यस्य अर्थः अवगतः वा? तर्हि अस्य कथं भवति प्रश्नः? सेवकः कं प्रशंस्य सुखं लभते। पञ्चममस्ति मालिनी सुरेखायै पुष्पगुच्छं प्रदाय जन्मदिने वर्धापनम् अर्पयति। अस्य कथं भवति प्रश्नः? मालिनी सुरेखायै किं प्रदाय जन्मदिने वर्धापनम् अर्पयति? साधु साधु। अधुना पूर्वक्रियापदेन ल्यप् संयोज्य वाक्यद्वयस्य एकमेव वाक्यं लिखामः। प्रथमम् अस्ति शिष्यः विद्यालयं प्रविशति, सः गुरुं प्रणमति। अत्र वाक्यद्वये क्रियाद्वयं वर्तते। कर्ता तु एकः एव। एका क्रिया प्रविशति इति, अन्या क्रिया प्रणमति इति। प्रथमक्रियापदं प्रविशति इति, तस्य क्त्वा प्रत्यये प्र विश् क्त्वा इति भवति। अत्र पूर्वं वर्तते प्र इति उपसर्गः, अनन्तरं विश् इति धातुः। तस्मात् क्त्वा इति प्रत्ययः धातोः पूर्वम् उपसर्गः वर्तते इति कारणेन क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। तथा प्र विश् य इति भवति। वाक्यद्वयस्य एकवाक्यकरणसमये द्वितीयवाक्ये विद्यमानः सः इति शब्दः न भवति। शिष्यः विद्यालयं प्रविश्य गुरुं प्रणमति। द्वितीयम् अस्ति छात्रा खटिकाम् आनयति, सा श्यामपट्टे लिखति।
अत्र वाक्यद्वये क्रियाद्वयं वर्तते। कर्तृपदं वर्तते छात्रा इति। एका क्रिया आनयति इति, अन्या क्रिया लिखति इति। पूर्वक्रियापदस्य क्त्वा प्रत्ययः भवति आ, नी, क्त्वा इति वर्तते। अत्र धातोः पूर्वम् आङ् इति उपसर्गः वर्तते। अतः क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। आ, नी, य इति भवति। वाक्यद्वयस्य एकवाक्यकरणसमये द्वितीयवाक्ये विद्यमानः सा इति शब्दः न भवति। अधुना वाक्यमेवं भवति, छात्रा कटिकाम् आनीय श्यामपट्टे लिखति। तृतीयं वर्तते, वानरः वृक्षम् आरोहति, सः जम्बुफलानि पातयति। अत्र वाक्यद्वये क्रियाद्वयं वर्तते। कर्ता तु एकः एव। प्रथमक्रियापदम् आरोहति इति, द्वितीयक्रियापदं पातयति इति। पूर्वक्रियापदस्य क्त्वा प्रत्ययः, तस्य स्थाने ल्यप् भवति। तदा आ रुह् क्त्वा इत्यत्र आ रुह् य आरुह्य इति भवति। वाक्यद्वयस्य एकवाक्यकरणसमये द्वितीयवाक्ये विद्यमानः सः इति शब्दः न भवति। वाक्यमेवं भवति, वानरः वृक्षम् आरुह्य जम्बूफलानि पातयति। चतुर्थम् अस्ति, आरक्षकाः सीमाप्रदेशं प्राप्नुवन्ति, ते देशं रक्षन्ति। अत्र कर्तृपदं किं वर्तते? आरक्षकाः इति। पूर्वक्रियापदं किमस्ति वदन्तु? एवं, प्राप्नुवन्ति इति। तर्हि तस्य क्त्वा प्रत्यये कथं भवति? प्र आप् क्त्वा इति भवति। धातोः पूर्वम् उपसर्गः वर्तते। अतः क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। तदा प्र आप् य प्राप्य इति भवति। अधुना वाक्यं कथं भवति? आरक्षकाः सीमाप्रदेशं प्राप्य देशं रक्षन्ति। पञ्चमम् अस्ति, देशभक्ताः मातृभूमिं प्रणमन्ति, ते सुखं लभन्ते। अत्र पूर्वक्रियापदं प्रणमन्ति इति। अस्य क्त्वा प्रत्यये प्र नम् क्त्वा इति भवति। पुनः क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। प्र नम् य प्रणम्य इति भवति। वाक्यमेवं भवति, देशभक्ताः मातृभूमिं प्रणम्य सुखं लभन्ते। सुहृदः, अस्मिन् पाठे वयम् एतान् अंशान् पठितवन्तः। ल्यप् इत्यत्र य इत्येव भवति। ल्यप् इति न भवति। लकारः पकारश्च न भवति। परिशील्य, विहाय इत्यादि। उपसर्गाः धातोः पूर्वं भवन्ति। अधिगच्छति, प्रक्षालयति इत्यादि। यदि धातोः पूर्वम् उपसर्गः अनन्तरं क्त्वा प्रत्ययः भवति, तदा तस्य क्त्वा प्रत्ययस्य स्थाने ल्यप् भवति। उदाहरणार्थं प्र नम् क्त्वा इत्यस्य प्र नम् य प्रणम्य इति। एतावता अस्माभिः 17 पाठस्य तृतीयः भागः पठितः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।